ನಮಸ್ತೆ, ರಾಮ್ಶ್ರೀ ಕ್ರಿಯೇಷನ್ಸ್ಗೆ ಸ್ವಾಗತ. ನಾನು ಶ್ರೀದೇವಿ. ಸಂಸ್ಕೃತ ಸಂಭಾಷಣಾ ಶಿಬಿರದ ವಿಡಿಯೋ ತುಣುಕುಗಳನ್ನು ಇಲ್ಲಿ ಪ್ರಸ್ತುತಪಡಿಸುತ್ತಿದ್ದೇನೆ. ಪುತ್ತೂರಿನ ಬೊಳುವಾರಿನಲ್ಲಿ ನವನೀತಂ ಸಭಾಂಗಣದಲ್ಲಿ ನಡೀತಾ ಇರುವಂತಹ 10 ದಿನಗಳ ಸಂಸ್ಕೃತ ಸಂಭಾಷಣಾ ಶಿಬಿರದಲ್ಲಿ ನಾನು ಕೂಡ ಭಾಗವಹಿಸ್ತಾ ಇದ್ದೇನೆ. ಸಂಸ್ಕೃತ ಭಾರತಿ ಹಾಗೂ ದೇವಸ್ಥಾನ ಸಂವರ್ಧನಾ ಸಮಿತಿ ಪುತ್ತೂರು ಇವರ ಜಂಟಿ ಆಶ್ರಯದಲ್ಲಿ ನಡೀತಾ ಇರುವಂತಹ ಈ ಶಿಬಿರವನ್ನು ನಡೆಸ್ತಾ ಇರುವಂಥದ್ದು ಬೇರೆ ಯಾರು ಅಲ್ಲ, ನನ್ನ ತಂಗಿ ಶ್ರೀಲತಾ. ನನ್ನ ತಂಗಿ ನಡೆಸ್ತಾ ಇರುವಂತಹ ಶಿಬಿರದಲ್ಲಿ ನಾನು ಕೂಡ ಶಿಬಿರಾರ್ಥಿಯಾಗಿ ಭಾಗವಹಿಸ್ತಾ ಇದ್ದೇನೆ. ಶಿಬಿರ ಶುರುವಾಗಿ ಈಗಾಗಲೇ 6 ದಿನಗಳು ಕಳೆದಿವೆ. ಏಪ್ರಿಲ್ 13ರಂದು ಶುರುವಾದ ಶಿಬಿರ ಇದು. ಶಿಬಿರದಲ್ಲಿ ಏನೇನಾಯಿತು ಅಂತ ಸ್ವಲ್ಪ ನೋಡಿ ಬರೋಣ. ಹಾಗೆ ಫಸ್ಟ್ ಟೈಮ್ ನನ್ನ ಚಾನಲ್ ನೋಡ್ತಾ ಇದ್ದೀರಾ ಅಂತೇಳಿ ಆದರೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಆಯಿತಾ. ವಿಡಿಯೋ ಇಷ್ಟವಾದರೆ ನಿಮ್ಮ ಫ್ರೆಂಡ್ಸ್ ಆ್ಯಂಡ್ ಫ್ಯಾಮಿಲಿ ಜೊತೆ ಶೇರ್ ಮಾಡಿ. ಏಪ್ರಿಲ್ 13ರಂದು ಬೆಳಗ್ಗೆ 10 ಗಂಟೆಗೆ ಹಿರಿಯರು ಕಿರಿಯರು ಸೇರಿ ದೀಪ ಬೆಳಗುವುದರ ಮೂಲಕ ಶಿಬಿರಕ್ಕೆ ಚಾಲನೆ ನೀಡಿದರು. ಶ್ರೀಮತಿ ಶ್ರೀಲತಾ ಅಭಿಜಿತ್ ಇವರು ಮೈಸೂರಿನ ಇಂದ್ರಪ್ರಸ್ಥದಿಂದ ಪುತ್ತೂರಿಗೆ ಬಂದು ಈ ಸಂಸ್ಕೃತ ಸಂಭಾಷಣಾ ಶಿಬಿರವನ್ನು ನಡೆಸಿಕೊಡುತ್ತಿದ್ದಾರೆ. पुरुषाणां कृते भवतः नाम, स्त्रीणां कृते मम नाम, स्वयं स्वस्य नाम, भवत्याः नाम किं, भवतः नाम किं, नामः नाम, भवतः नाम, भवत्याः नाम, मम नाम, परिचयम् अवगतम्. भवतः नाम किं, सम्यक्. मम नाम गणेशः, कृष्णः, आञ्जनेयः, विवेकानन्दः, रामकृष्ण परमहंसः, बुद्धः,
सुभाष चंद्र बोसः। सुभाष चंद्र बोसः। एषः कः? भगत भगत सिंहः। भगत सिंहः। अम्बेडकरः। अम्बेडकरः। भारत माता। भारत माता। दुर्गा। दुर्गा। सरस्वती। सरस्वती। लक्ष्मीः। लक्ष्मी। सः कः गणेशः? सः गणेशः। सः दर्शयतु, हस्ते दर्शयतु, सम्यक् अभिनयं कुर्वन्तु, अभिनय ಮಾಡಿ ಹೇಳಿ ಅವನು सः सः हस्तं सम्यक् सः गणेशः। लज्जा मास्तु सर्वे कुर्वन्तु कृपया सर्वे कुर्वन्तु लज्जा नाचिके ಮಾಡಬೇಕು ಅಂತಿಲ್ಲ वयं सर्वे संस्कृत छात्राः अहमपि अहं पंडिता न किञ्चिदेव पठितवती ಸ್ವಲ್ಪವೇ ಕಲಿತದ್ದು ನಾನು ಈಗ ಪಾಠ ಮಾಡಲಿಕ್ಕೆ ಬಂದಿದ್ದೇನೆ ಅಷ್ಟೇ ಗೊತ್ತಿರೋದನ್ನು ಹೇಳಿಕೊಡುವ ನಮ್ಮೊಟ್ಟಿಗೆ ಜನ ಬೇಕು ಸಂಸ್ಕೃತದಲ್ಲಿ ಹೆಚ್ಚು ಕಲಿತವರಿಲ್ಲ ಮಾತಾಡಲಿಕ್ಕೆ ಜನ ಇಲ್ಲ ಹಾಗಾಗಿ ಹೆಚ್ಚಿನವರಿಗೆ ತಲುಪಬೇಕು ಅಂತ ಬಂದದ್ದಷ್ಟೇ ನಾನೇನು ಪಂಡಿತೆ ಅಲ್ಲ ನೀವು ಕೇಳಿದ ಎಲ್ಲ ಪ್ರಶ್ನೆಗೆ ನಾನು ಉತ್ತರ ಕೊಡ್ತೇನೆ ಅಂತಲೂ ಇಲ್ಲ ಎಂತ ಗೊತ್ತುಂಟು ಅದನ್ನು ಹೇಳಿಕೆ ಬಂದಿದ್ದೇನೆ ಅಷ್ಟೇ ಸಹ ಹಾಗಾಗಿ ಅಭಿನಯ ಮಾಡಿ ಎಲ್ಲರೂ ಅಭಿನಯ ಮಾಡಿ ನಾಚಿಕೆ ಮಾಡಬೇಡಿ ಸಹ ಗಣೇಶಃ सः गणेशः। गणेशः एषः कः एषः दर्शयतु हस्तम् एषः कृष्णः ब्रह्मदेवः। अरुन्धत्याः पतिः वसिष्ठः। कस्याः पतिः रामः सीतायाः पतिः रामः। कस्याः पतिः कृष्णः सत्यभामायाः पतिः कृष्णः। कस्याः पतिः अर्जुनः सुभद्रायाः पतिः अर्जुनः। पार्वती का पार्वती यारु शिवस्य पत्नी शिवस्य शिवस्य पत्नी पार्वती कस्य पत्नी पार्वती शिवस्य पत्नी पार्वती पार्वती का पार्वती शिवस्य पत्नी। शिवः कः पार्वत्याः पतिः शिवः कस्याः पतिः ब्रह्मदेवः सरस्वत्याः पतिः ब्रह्मदेवः। सरस्वत्याः पतिः ब्रह्मदेवः वसिष्ठः कः वसिष्ठः अरुन्धत्याः पतिः। वसिष्ठः अरुन्धती का वसिष्ठः पत्नी वसिष्ठस्याः वा वसिष्ठस्य वसिष्ठस्य पत्नी अरुन्धती। अरुन्धती कृष्णः कः कृष्णः सत्यभामस्य कृष्णस्य पतिः। पत्नी का शिवस्य पत्नी का शिवस्य पत्नी पार्वती। पार्वत्याः पतिः कः पार्वत्याः पतिः शिवः। उत्तिष्ठतु भवती अपि उत्तिष्ठतु प्रश्नं करोतु कस्याः रामस्य पत्नी का रामस्य पत्नी सीता किञ्चित् निधानगत्या वदतु सर्वे अवगच्छन्तु
ಬುಧವಾಸರः ಇದಾನಿಂ ಸಮಯಃ ಕಃ ಈಗ ಸಮಯ ಎಷ್ಟು ಪಶ್ಯತು ಘಟೀಂ ಪಶ್ಯತು ಪಶ್ಯತು ಘಟೀಂ ಪಶ್ಯತು ಅನಿತಾ ವೇದಂ ಪಠತಿ ಅನಿತಾ ವೇದಂ ಪಠತು ಓದು ಭವಂತಃ ಘಟೀಂ ಪಶ್ಯತು ಅನಿತಾ ವೇದಂ ಪಠತಿ ತಥಾ ಭವಂತಃ ಅನಿತಾ ಇದ್ದಲ್ಲಿ ಬಹುವಚನ ಹಾಕಿದ್ದೇನೆ ಭವಾನಿನ ಬದಲು ಭವಂತಃ ಘಟಿ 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 ಯಥಾ ಕಾದಂಬರಿ ಘಟಿ ಘಟಿ ಪಶ್ಯತು ಪಶ್ಯತು ಪಠತಿ ಇದರಲ್ಲಿ ನಾನು ಯಾವುದನ್ನು ಹಾಕಿದ್ದೇನೆ ಈಗ ಗಚ್ಚತು ಈ ರೂಪವನ್ನು ಹಾಕಿದ್ದೇನೆ ಪಶ್ಯತಿ ಇದ್ದದೇನಾಯ್ತು ಪಶ್ಯತು ಭವತು ಭವಾನ್ ಪಶ್ಯತು ನೀವು ನೋಡಿ ನಾವು ಬಹುವಚನದಲ್ಲಿ ಹೇಳುತ್ತಲ್ಲ ಭವಾನ್ ಅಂದ್ರೆ ನೀನು ಅಂತ ತಗೊಳ್ಳುವ ನೀನು ನೋಡು ನೀವು ನೋಡಿ ಘಟಿ ಪಶ್ಯತು ಇದಾನಿ ಕಹ ಸಮಯ ಘಟಿ ಪಶ್ಯತು ದಶವಾದನಂ ವಾ ಚತ್ವಾರಿಂಶತ್ಯಧಿಕ ದಶವಾದನಂ ಚತ್ವಾರಿಂಶತ್ 40 ನಿಮಿಷ ಹೆಚ್ಚು ಚತ್ವಾರಿಂಶತ್ ಅಧಿಕ ಚತ್ವಾರಿಂಶತ್ಯಧಿಕ ದಶವಾದನಂ ಇದನ್ನು ಮಾತ್ರ ಯಾವ ಪಶ್ಯಂತು ಈ ಗಡಿಯಾರ ಈ ಕೊಟ್ಟು ಗಡಿಯಾರವನ್ನೇ ನೋಡಿಲ್ಲ ಇದಾನಿ ಕಹ ಸಮಯ ಪಂಚವಾದನಂ ಪಂಚವಾದನಂ ಎಲ್ಲ ಸಪಾದ ಗಡಿ ರೆಡಿ ಇಟ್ಟಿದ್ದೀರಾ ಗೊತ್ತಾಯ್ತು पञ्चवादनं सपाद पञ्चवादनं भवती किञ्चित् संस्कृतं जानाति वा ಸ್ವಲ್ಪ ಸಂಸ್ಕೃತ ಗೊತ್ತಾ ಶಾಲೆಯಲ್ಲಿ भवती जानाति इदानीं कः समयः सपाद पञ्चवादनम् भवतः गृहं कुत्र अस्ति भवत्याः गृहं कुत्र अस्ति कुतः कदा अभवत् चषकः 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 चषकाः सम्यक् बहुवचनम् एकवचनं बहुवचनं बहुवचनम् अस्ति चेत् चषकः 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 एकं द्वे त्रीणि एकं द्वे त्रीणि कति चषकाः सन्ति त्रीणि सम्यक् पुनः अनन्तरं चषकः पुल्लिङ्गे अस्ति अतः त्रीणि भवति त्रयः चषकाः विशेषणपदं भवति सुन्दर सुन्दरी हुडुगी सुन्दरं पुष्पम् एवं ನಾವು ಯಾವ ಪದ ಹೇಳ್ತೇವೆ ಅದಕ್ಕೆ ಹಿಂದೆ ವಿಶೇಷಣ ಸೇರಿಸ್ತೇವೆ ಸೊ ಆ ವಿಶೇಷಣ ಪದ ಯಾವ ಪದ ಉಂಟು ಅದರ ಹಿಂದೆ ಏನುಂಟು ಅದಕ್ಕೆ ತಕ್ಕಾಗಿ ವಿಶೇಷ ಶೃಗಾಲಹ ಇರುತ್ತೆ ನದಿ ಏಕಃ ಶೃಗಾಲಹ ಕೋಟನಾಸ್ತಿ एवमपि कर्तुं शक्यते प्राणी इति अर्थः एकः अधुना सर्वे कुर्वन्तु हसामः सन्तोषेण संस्कृतं जानीमः वदन्तु एकः शृगालः एकः शृगालः
ಗಚ್ಚತಿ ಇತೋಪಿ ಗಚ್ಚತಿ ಇನ್ನೂ ಹೋಗ್ತದೆ ಇತೋಪಿ ಗಚ್ಚತಿ कुर्वन्तु अभिनयम् आगच्छन्तु पुरतः आगच्छन्तु पृष्ठतः मास्तु तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते शान्तः जायते शान्तः जायते खिन्नः जायते शान्तः जायते खिन्नः जायते सः शान्तः जायते खिन्नः जायते सः किं करोति ಏನು ಮಾಡ್ತದೆ ಸಹ ಏನು ಮಾಡ್ತದೆ ಸಹ ಕಿಂ ಕರೋತಿ ಅಗ್ರತಃ ಪಶ್ಯತಿ ವಾಮತಃ ವಾಮತಃ ಅಂತೆ ವಾಮತಃ ಪಶ್ಯತಿ ಲೆಫ್ಟ್ ಹ್ಯಾಂಡ್ ಲೆಫ್ಟ್ ವಾಮತಃ ಪಶ್ಯತಿ ವಾಮತಃ ಪಶ್ಯತಿ ಅಲ್ಲ पश्यति वामतः पश्यति दक्षिणतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति पृष्ठतः पश्यति वामतः पश्यति वामतः पश्यति दक्षिणतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति पृष्ठतः पश्यति जायते किमपि न लभते अतः पुनः पुनः इतोपि गच्छति अग्रतः पश्यति वामतः पश्यति पश्यति द्राक्षालता पश्यति द्राक्षालता सः पश्यति द्राक्षालता द्राक्षाफलम् पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् द्राक्षालता ನೋಡ್ತದೆ ಲತಾ ಅಂದ್ರೆ पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु पश्यते च दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि लतासु दृश्यते च तत्फलम् ಮೇಲೆ ಮೇಲೆ ಕಾಣ್ತಾ ಉಂಟು उपरि उपरि ಮೇಲೆ ಮೇಲೆ ಸ್ವರವೇ ಹೋಗ್ತಾ ಉಂಟು उपरि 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 लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् किं करोति सः किं करोति ಏನು ಮಾಡ್ತದೆ ಅದು ಏನು ಮಾಡ್ತದೆ करोति सः किं करोति ಉತ್ಪತತಿ ಉತ್ಪತತಿ ಉತ್ ಮೇಲೆ ಪತತಿ ಬೀಳ್ತದೆ ಹಾಕ್ತದೆ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಉತ್ಪತತಿ ಹಾಲು ಬೀಳಲೇಬೇಕು ಅದಕ್ಕೆ ಮೊದಲೇ ಸಂಸ್ಕೃತದಲ್ಲಿ ಉತ್ಪತತಿ ಅಂತಲೇ ಇಟ್ಟಿದ್ದಾರೆ ಹಾಕ್ತಾನೆ ಅಲ್ಲ ಹಾಲು ಬೀಳ್ತಾನೆ ಹಾರಿದ್ರೆ ಮತ್ತೆ ಬೀಳ್ತಾನೆ ಉತ್ಪತತಿ ಹಾಕ್ಬೇಕು ಅಂತ ಹೇಳೋದು ಉತ್ಪತತಿ ಏಕವಾರಂ उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति
गच्छामि गृहं गृहं दृश्यते वा कान्तदा समयः कः घटीं पश्यतु समयः कः सार्ध एकादशवादन इतोपि 30 निमिषाणि सन्ति अहं गृहं गच्छामि गृहे अस्मि नानीಗ ಮನೆಗೆ ಹೋಗಿದ್ದೇನೆ ಮನೆಯಲ್ಲಿದ್ದೇನೆ गृहतः गच्छामि देवालयं गच्छामि विशुपर्वः अस्ति देवालये पूजां करोति पुरोहितः पूजां गच्छामि देवालयतः शालां गच्छामि देवालये अहमस्मि इदानीं देवालयतः गच्छामि शालां गच्छामि अहं शालां गच्छामि तत्रासीत् रामः विद्यालयं गच्छति अहं विद्यालयं गच्छामि विद्यालयस्थाने शाला इति वदामि शाला विश्व ಅಂತ ತಿಳ್ಕೊಳ್ಳಿ अद्य विशेषदिनः अस्ति पुत्री किं कुर्मः अद्य पठामि मिष्टान्नं मिष्टान्नम् अनन्तरं किम् इच्छति भवती पोलिका करोमि वा पोलिका पोलिका अनन्तरं व्यञ्जनं करोमि व्यञ्जनं खादनीयमेव शाकानि मास्तु इति न वक्तव्यं कस्य आलुकस्य व्यञ्जनं वा भवती इच्छति वा किम् इच्छति किमपि इति वदति किमपि यावदेव आलुकस्य व्यञ्जनं करोमि आलुकस्य व्यञ्जनं भवती पायसं करोमि वा फलसफलस्य पायसं कोऽपि आगतवन्तः पश्यन्तु रे सचिन् महोदयः आसन्दम् आनयतु उपविशतु महोदय बहु दिनानन्तरम् आगतवान् कथम् अस्ति गृहे सर्वं कुशलं वा अम्मा कुशलिनी वा पिता कथमस्ति कुशली वा किं ददामि पानीयं किमपि स्वीकरोतु चायं करोमि वा किञ्चिदेव काफीपेयम् इच्छति वा जलम् आवश्यकं वा किञ्चित् ददामि वा ददातु पुत्री आगच्छतु किञ्चित् जलं ददातु एकः विशेषः कः विशेषः मम गृहे एकं पूजा अस्ति वा प्रापरश्वः वा अद्य कः वासरः अद्य गुरुवासरः श्वः शुक्रवासरः प्रापरश्वः वा परश्वः वा प्रापरश्वः कः वासरः शनिवासरे पूजा अस्ति वा कदा ಆದಿತ್ಯ ಭಾನುವಾರ ಪರಶು ಆಗಿ ಬರಬಾರ್ದು परश्वः अद्य गुरुवासरः श्वः शुक्रवासरः परश्वः शनिवासरः प्रापरश्वः विरामः अस्ति अतः गच्छामः सर्वे गच्छामः
ಸಪಾದ ಸಫಲವಾದರೆ ಸತ್ಯನಾರಾಯಣ ಪೂಜಾ ಸಪಾದ ಕಿಲತಿ ಸಪಾದ ಖಾದಾಮಃ ಗಚ್ಚಾಮಃ ವಯಂ ಸರ್ವೇ ಗಚ್ಚಾಮಃ ಅಸ್ತು ಚಿಂತಕಿ ವಿದ್ಯಾರ್ಥಿಗಳ ಕಾರ್ಯನಿರತರಲ್ವಾ ಈಗ ಅಥವಾ ಆರೋಗ್ಯ ಸಮಯದಲ್ವಾ चिकित्सालय गतवान् तस्य पिता चिकित्सालयं गतवान् किं तक्रं करोति वा तक्रमिच्छति वा भवान् करोति सम्यक् करोति तक्रं शीघ्रं शीघ्रं तक्रम् आगतः अस्ति भवान् आतपे आगतवान् विद्यन्ते आतपे आगतवान् अस्माकमेव देवः अस्ति अस्माकमेव देवः अस्ति कथं करोमि अहं प्रतिदिनं कथं करोमि सम्यक् अस्ति वा उत्तमं ब्रह्मकार्ये बहु उत्तमम् अस्ति कथं भवान् इदानीं किं करोति पठति वा वाटिकायां किमस्ति इदानीं ओ पनसफलम् अस्ति वा आम्रफलानि अपि अस्ति वा ओ आम्रफलानि अनन्तरं कडलिकामस्ति वा वानराः सन्ति वा ओ वाटिकायां वानराः सन्ति अतः कडलिफलमेव नास्ति मम कृते वा धन्यवादः पुत्री ओ भवत्याः कृते माधुरे इदानीम् आगतवान् अस्ति इदानीमेव गच्छति चेत् उपविशतु सम्भाषणं कुर्मः अनन्तरं वाटिकायां कर्मकरः आगच्छति वा कति जनाः कर्मकराः सन्ति आगच्छन्ति अद्य केवलं त्रयः कर्मकरः वा त्रयः एव कर्मकराः आगतवन्तः देवीनामेव कार्याणि बहूनि सन्ति तदेव भवति ऋणं कर्तव्यं सर्वं करणीयं स्वच्छता करणीयं गोशाला स्वच्छता करणीयं कर्मकराः न आगच्छन्ति चेत् कार्यमेव न अग्रे चलति भोजनं कुर्मः वा ऊर्जा अस्ति मम तु बहु ऊर्जा अस्ति किञ्चित् भोजनं कृत्वा गच्छतु अस्तु स्थालिकानयतु पुत्री चषके जलं भवतु भवती अपि उपविशतु अहं परिवेशयामि स्थालिकाद्वयमस्ति वा भवान् प्रोञ्जः तत्रैव अस्ति वा पुत्री हस्तप्रक्षालनं करोति प्रोञ्जः ददातु आगच्छतु ओ पटस्य उपरि जलमस्ति अन्नं परिवेशयामि प्रथमं व्यञ्जनं किल लवणं स्थापयामि लवणम् अनन्तरं किं स्थापयामि भवन्तः वदन्तु तदेव स्थापयामि सर्वमस्ति पाकशालायां सर्वमस्ति अद्य विशुपर्वणः विशेषदिनः अस्ति सर्वं कृतवती आर्डर् कृतवती अस्तु पायसं पायसमपि अस्ति पाकशालायाम् फलम् किम् आनयामि अन्नपरिवेषणं
द्वयमस्ति एकमेव स्थापितं व्यञ्जनम् आलुकस्य स्थापितम् इतोपि एकं विशेषदिनः व्यञ्जनद्वयं भवति तस्य वृन्ताकस्यमस्ति किं पनसफलस्य शाखा अस्ति व्यञ्जनद्वयम् अभवत् घृतेन सह खादितुं शक्यते खादतु अनन्तरं सारः परिवेष्यते सारः आगच्छति परिवेशयामि वा इतोपि किञ्चित् इतोपि पर्याप्तं स्थापयामि वा अत्र वा तत्र वा मध्ये स्थापयामि कटुः अस्ति वा लवणं किञ्चित् अधिकं वा सम्यक् अस्ति वा किञ्चित् अन्नं परिवेशयामि वा अन्नं सम्यक् खादनीयं नेष्टव्यं पायसम् इदानीमेव अन्ते स्थापयामि क्वथितं वृन्ताकस्य क्वथितं बदनेकायि क्वथितं जलं पूरयामि वा जले किञ्चित् जलम् अधिकं न पिबति वा इतोपि जलं पूरयामि वा खादतु सेवनम् आनयामि सेवनं वा प्रथमं पायसं वा क्वथितम् अभवत् पुत्तूरुमध्ये कथं चलति तदेव करोमि कायिमुडि आद्मेले प्रथमं सेवनं स्थापयामि वृन्ताकस्य वृन्ताकस्य क्वथितम् अभवत् अन्नं किञ्चित् सेवनं स्थापयामि वा सेवनं पायसं बहुमात्रमस्ति वा कस्य पायसं वदतु कस्य पायसं यावद् पायसं कदलीफलस्य सम्यक् कदलीफलस्य पायसम् इतोपि किञ्चित् स्थापयामि वा पुनः किञ्चित् इतोपि आनयामि वा इतोपि आनयामि वा इतोपि तक्रमानयामि वा पायसं पुनः वा व्यञ्जनम् इच्छति एकः पनसफलस्य व्यञ्जनं पुनः स्वीकरोति भवत्याः कृते अस्ति स्थापितमस्ति क्षम्यतां खादतु पोलिका अस्ति पोलिकाद्वयं वा होळिगे अस्ति पोलिका घृतं पोलिकायाः उपरि घृतं स्थापयामि इतोपि किञ्चित् ಇದು ಏಕಂ पोलिकानयामि वा घृतं वा क्षीरं वा तस्य उपरि दधि अपि स्थापयति केचन बेळ्ळारि सीमे मध्ये दधि स्थापयित्वा पोलिका खादति मोस्राकि होळिगे नारिकेलस्य क्षीरं कस्य कृते स्थापितवती अस्मि नारिकेलस्य क्षीरं अभवत् तन्त्रम् इड्लिका नास्ति अद्य न कृतवती
इड्ली नंतर साखर साखळ्यांनी भवतो सर्व भवति वा साखर साखरं स्थापय उपदंशः न स्थापितवती अवलेहः अपि नास्ति वक्तव्यं सम्यक् वदतु पुत्री बन्धुः एव मम बन्धुः एव सः न आगतवान् जानाति मम गृहं सर्वं जानाति मार्जनं करोतु कृपया अस्तु धन्यवादः पुनः एकवारम् आगच्छतु शुक्रवासरे पूजायां वयं सर्वे आगच्छामः पुनः मिलामः धन्यवादः मुमुक्षा निवारणम् अभवत् वा ಹೊಟ್ಟೆ उदरं पूर्णं वा परिपूर्णं वा धन्यवादाः काटः काटः चापे काटः काटः समीकरणं करोति पुटीकरणं पुटीकरोति मास्तु वस्त्रं पुटीकुर्मः शुष्कं भवति आतपे वस्त्रः क्षालयामः तोळिदेवे अनन्तरं स्थापयामः आतपे बिसिलल्लि हाक्तेवे शुष्कः भवति तदा आनयामः पुटीकुर्मः मडचु पुटीकरणं समीकरणं इस्त्री हाकुವುದು समीकरणं समीकरणं कुर्मः आगच्छतु कुत्रापि लोकहितं मम करणीयं न दातु दुःखं गणनीयं न च निजसौख्यं मननीयं कार्यक्षेत्रे करणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं दुःखसागरे करणीयं कष्टपर्वते चरणीयं विपत्तिविपिने भ्रमणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे तत्र मया सन्तरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् सार्ध अष्टवादनपर्यन्तम् अहं पूजा करोमि नववादनतः सार्धदशवादनपर्यन्तम् मध्याह्न भगिनी मध्याह्नः साङ्गे मध्याह्नः भगिनी वदतु इदानीं नव भवति एव पर्यन्तं
चतुर्विंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः विंशत् एकत्रिंशत् द्वात्रिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् ददाति धनं ददाति सः धनं ददाति सः भिक्षुकस्य कृते धनं ददाति सः आभरणं ददाति रमायाः कृते आभरणं ददाति सः रमायाः कृते आभरणं ददाति सः लतायाः कृते फलं ददाति फलं ददाति भगिन्याः चित्रं ददाति चित्रं ददाति सख्याः कृते शाटिकां ददाति ददाति पुनः एकवारं वदन्तु सः जन्मदिनमिदम् ऐप्रिय सखा सर्वदा मुदं प्रार्थयामहे भवशतायुषी ईश्वरः सदा मां च रक्षतु पुण्यकर्मणा कीर्तिमर्जया जीवनं तव भवतु सार्थकम् जन्मदिनमिदम् ऐ प्रिय सखा शुभजन्मदिनं ते शुभजन्मदिनं ते शुभजन्मदिनं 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 ते दीर्घमायुष्यम् नितराम् आरोग्यम् अभिवृद्धिं च
ಅಮಾತ್ಯ ಚಂದ್ರನಿಗೆ ಜನ್ಮದಿನದ ಶುಭಾಶಯಗಳನ್ನು ಹೇಳಿದೆವು. ಸಮಾರೋಪ ಸಮಾರಂಭದ ವಿಡಿಯೋ ತುಣುಕುಗಳೊಂದಿಗೆ ಮತ್ತೆ ಬರುತ್ತೇನೆ. ಧನ್ಯವಾದಗಳು.